ॐ नमशिवाय श्रीगुरुभ्यो नमः कलाभ्यां चूडालङ्कृतशशिकलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोकर्त्रिभवनशिवाभ्याम् हृदि पुनर्भवाभ्यामानन्दस्फुरदनुभवाभ्यां नतिरियम् गळन्ति सिम्भो त्वच्चरितसरितः किल्बिशरजो दळन्ति धीकुल्या सरणिषु पतन्ती विजयताम् ी संसारभ्रमणपरितापोपशमनम् वसन्ती मच्चेतो ह्रदभुवि शिवानन्दलहरी त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारम् चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीनामपि निकटभाजामसुलभम् चिरं याचे शिम्भो शिव तव पदाम्भोजभजनम् शास्त्रे वैद्ये सकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्व चतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञप्रथितकृपया पालय विभो घटो वा भृत्पि प्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरसमनम् वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जे निवसतु वचस्तोत्र भणितौ करश्चार्भ्यर्चायां श्रुतिरपि कथा तवध्याने तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थान्कैर्वा परमशिव जाने परमतः यथा बुद्धिः सुक्त रजतमिति काचास्मणिमणिः जले पैष्ठे क्षीरं भवति मृगतृष्णासु सलिलम् तथा देवभ्रान्त्या भजति भवदन्यं जडजनो महादेवे सं मनसि च न मत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमादं जडमतिः समर्प्यैकं चेतस्सरसिजमुमानाध भवते सुखेनैव स्थातुं न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं मसकता पशुत्वं कीटत्वम् भवतु विहदत्वादिजननं सदा त्वत्पादाब्जस्मरणपरमानन्दलहरी विहारासक्तं चेत् हृदयमिह किं तेन वपुषा